यथानिनादिरुहातिः गीतवानस्य महिमा अतोहोज्याग्य पुरुषः पाधो स्वशभूतानि श्रीपादस्य बन्दिः श्रीपाधोद्भ उत्पय पुरुषः पाधोस्त्येवः वा उत्पन्नः तो विश्वजगमहात् नाशनाशने अभीतस्मदिव्रजायतः विराजो आदिपुरुषः सुजातो अत्यरिचितः पश्मद्भूमिमदोपुरः यत्पुरुषेण अवीशः देव यजमन्तः सन्तो आस्य राज्यं ग्रीष्म इद्मशब्दभिः सप्तहस्य सम्मदीदः सप्तस्तनीदकृतः देवः यद्वज्रं तन्मनः अवद्वन् पुरुषं पशुं तं यज्ञं बर्हिषि प्रोक्षः पुरुषं जातमाकृतः येन देव अयन्तः वयव्यहान् अरण्यं ग्रमाचहे तस्मद्याज्यासृतः शुचस्तमानि जज्रे चेन्दाग्रं सज्जरे तस्मज्जस्ताजतः तस्मदन्तके चोपयादातः गावो अजज्रे तस्मज्जाता जावयः यत्पुरुषं व्यादधुकतीधः व्यकल्प्यान्मुखं किमस्त्यं का बाहुः का उपदिष्टः ब्राह्मणोऽस्त्यमुखं मासिः बाहुराजन्नकृतः ऊरुदस्य यद्वैश्यः वाद्यं शूद्रजायतः चन्द्रमनसो जातः चक्षुःसूर्यजायतः मुखनित्यप्राणधुर्जायतः नाभ्यन्तरिक्षं शीर्णोदस्समर्थः आद्भ्यं भुवनिषदं कल्पयान्